श्रीभगवानुवाच असंशयं महाबाहो। श्रीभगवानुवाच असंशयं महाबाहो। श्रीभगवानुवाच असंशयं महाबाहो। मनो दुर्निग्रहं चलं। मनो दुर्निग्रहं चलं। मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय। अभ्यासेन तु कौन्तेय। अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। वैराग्येण च गृह्यते। वैराग्येण च गृह्यते। श्रीभगवानुवाच असंशयं महाबाहो। मनो दुर्निग्रहं चलम्। श्रीभगवानुवाच असंशयं महाबाहो। मनो दुर्निग्रहं चलम्। श्रीभगवानुवाच असंशयं महाबाहो। मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। श्रीभगवानुवाच असंशयं महाबाहो। मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। श्रीभगवानुवाच असंशयं महाबाहो। मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। श्रीभगवानुवाच असंशयं महाबाहो। मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते।